ॐ नमो भगवते वासुदेवाय। चतुर्थो स्कन्धः। अथ एकोनविंशोऽध्यायः। मैत्रेय उवाच। अथादीक्षत राजा तु हयमेधशतेन सह ब्रह्मावर्ते मनुक्षेत्रे यत्र प्राची सरस्वती तदभिप्रेत्य भगवान् कर्मादिशयमात्मनः शतक्रतुर्नममृषे पृथोर्यज्ञमहोत्सवम् यत्र यज्ञपतिः साक्षात् भगवान् हरिरीश्वरः अन्वभूयतः सर्वात्मा सर्वलोकगुरुप्रभुः अन्विदो ब्रह्म सर्वाभ्यां लोकपालैः सहानुगैः उपगीयमानो गन्धर्वैर्मुनिभिश्चाप्सरोगणैः सिद्धा विद्याधरा दैत्या दानवा गुह्यकादयः सुनन्दनन्दप्रमुखाः पार्षदप्रवराहरेः कपिलो नारदो दत्तो योगेशासनकादयः तं मन्वीयुर्भागवताये च तत्सेवनोत्सुकाः यत्र धर्मदुःखा भूमिः सर्वकामदुःखा सती दोग्धिस्मापीत्पतीतार्थान् यजमानस्य भारत ऊहु सर्वरसानद्यः क्षीरद्यन्नगोरसान् तरवो भूरिवर्ष्माणः प्रासूयन्दमधुच्युतः सिन्धवो रत्ननिकरान् गिरयोऽन्नं चतुर्विधम् उपायन्नमुपाजगृः सर्वे लोका समापालकाः इदिच्छाधोक्षजेरशस्य हृदोस्तु परमोदयम् असूयन् भगवानिद्रः प्रदिखादमचीकरत् चरमेणाश्वमेधेन यजमाने यजुष्पतिम् वैन्ये यज्ञपशुं स्पर्धन् नपोवाकत्तिरोहितः तमत्रिर्भगवानैक्ष त्वरमाणं विहाय सा आमुक्तमिव पाखण्डं यो धर्मे धर्मविभ्रमः अत्रिना चोदितो हन्तुं पृथुपुत्रो महारथः अन्वधावद संक्रुद्ध तिष्ठ तिष्ठेति चाब्रवीत् तं तादृशाकृतिं वीक्ष्य मेने धर्मं शरीरिणं जडिलं भस्मनाचन्नं तस्मै बाणं न मुञ्जति वदानिवृतं तं भूयो हन्तवेत्रिरचोदयद् जहि यज्ञहनं ताद महेन्द्रं विबुधादमम् एवं वैन्यः सुतः प्रोक्त त्वरमाणं विहाय सा अन्वद्रवदभिक्रुद्धो रावणं गृध्रराडिव स्वोष्वं रूपं च तद्विता तस्मा अन्तर्हितस्वराड् वीरस्वपशुमादाय पृथुरुक्न्यमुपेयिवान् तत्तस्य चाद्भुतं कर्म विचक्ष्य परमर्षयः नामधेयं ददुस्तस्मै विजिताश्व इति प्रभो उपसृज्यत्तमस्तीव्रं जहाराश्वं पुनर्हरिः चशालयुपदच्छन्नो हिरण्यरशनं विभुः अत्रिसन्दर्शयामास त्वरमाणं विहाय सा कपालखड्वाङ्गधरं वीरो नैनमदादग अत्रिणा चोदितस्तस्मै सन्ददे विशिखं वृषा सोऽश्वं रूपं च तद्विद्वा तस्तावन्दर्हितस्वराड् वीरश्चास्वमुपादाय प्रत्ययज्ञमबदाव्रजद् तदवक्यं हरे रूपं जगृहु ज्ञानदुर्बलाः यानि रूपाणि जगृहे इन्द्रो हयजिहीर्षया तानि पापस्य खण्डानि लिङ्गं खण्डमिहोच्यते एवमिन्द्रे हरत्वश्यं वैन्ययज्ञजिघासया तद्गृहीतवसृष्टेषु पाखण्डेषु मतिर्नृणां धर्म इत्युपधर्मेषु नग्नरत्नपडादिषु प्रायेण सञ्जते भ्रान्त्या पेशलेषु च वाग्मिषु तदभिज्ञाय भगवान् पृथुपराक्रमः इन्द्राय कुपितो बाणम् आदत्तोद्यतकार्मुकः तमृत्विजशक्रवदाभिसन्धितं विचक्ष्य दुष्प्रेक्ष्य महसह्यरं हसं निवारयामासुरको महामते न युज्यते त्राव्यदन प्रचोदितात् वयं मरुत्वन्दमिहार्तनाशनं वयामहे त्वच्छ्रवसा हतस्विषम् आयातयामोपकवैरनन्दरं प्रकस्य राजन् जुगवाम ते हितम् इत्यामन्त्रक्रतुपदिं विदुर् आस्य चित्तो शुरुषा
स्वगृत्रासान् जुह्वदो अभ्येते स्वयंभु प्रत्यशेकदा न वन्द्यो भगवानिन्द्रो यद्यज्ञो भगवत्तनुः यं जिङ्घास्तयज्ञेन यस्येष्टास्तनवत्सुराकाम् इतदिदं पश्यदमहर्धर्म अव्यद्धिकरं द्विजाः इन्द्रेणानुष्ठितं राज्ञः कर्मैदद्विजिखां सदा पृथुकीर्ते पृथोर्भूय आर्तह्येको न शक्ततृका अलं ते क्रतुभिः स्वष्टैर् ऐभ्यभवान्मोदधर्मवित् नैवात्मे महेन्द्राय रोषमाहर्तुमहर्हसि उभावभिः भद्रं ते उत्तमश्लोकविग्रहौ मास्मिन् महाराज कृदास्म चिन्तां निशामयास्मद्विज आदृतात्मा यद्ध्यायदो दैव कतुं न कर्तुं मनोतिरुष्टं विशदे तमोन्दं क्रतुर्विरमदामेश देवेषु दिरवग्रहः धर्मव्यधिकरो यत्र पाखण्डैरिन्द्रियनिर्मितैः एभिरिन्द्रोपसंसृष्टैः पाखण्डैर्हारिभिर्जनं ह्रियमाणं विजैष्वैनं यस्ते यज्ञद्रुदश्वमुड् भवान् परित्रातुमिहावतीर्णो धर्मज्ञानानां समयानुरूपं वेनापचारादवलुप्तमद्य तद्देहदो विष्णुकलासि वैन्यां सत्वं विमृश्वास्य भवं प्रजापते सङ्कल्पनं विश्वसृजां पिपीहृदि ऐन्द्रीं च मायामुपधर्ममातरं प्रचण्डपाकण्ठपदं प्रभोजहि मैत्रेय उवाच इत्थं सलोक गुरुणा समादिष्टो विशाम्बदिः तदा च कृत्वा वात्सल्यं मग्नो नापीच्छ सन्ददे कृदावभृतस्नानाय पृथवे भूरि कर्मणे वरान् ददुस्ते वरदाये तद्बर्हिषि तर्पिताः विप्रा सत्याशिषस्तुष्टाः श्रद्धया लब्धदक्षिणाः आशिषो युयुजुः क्षत्तर् आदिराजाय सत्कृताः त्वया कूदा महाबाहो सर्व एव समागताः पूजिता दानमानाभ्यां पितृदेवर्षिमानवाः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्धे पृथुविजये एकोनविंशोऽध्यायः सर्वत्र गोविन्दनाम संकीर्तनं गोविन्दा गोविन्द नारायण अखिल गुरु भगवन् नमस्ते।